पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अस्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविद् अधश्चोर्ध्वं प्रस्तुतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृद्धकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययम् शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयत् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते वामाविश्य च भूतानि नादयाम्यहमोजसा सुष्टामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। మీకు ఇన్ఫార్మ్ చేయలేదు మేడం?